श्रीपरमात्मने नमः। श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। अथ एकादशोऽध्यायः। अथ एकादशोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। मदनुग्रहाय परमं। मदनुग्रहाय परमं। गुह्यमध्यात्मसञ्जितं। गुह्यमध्यात्मसञ्जितं। यत्त्वयोक्तं वचस्तेन। यत्त्वयोक्तं वचस्तेन। मोहोऽयं विगतो मम। मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां। भवाप्ययौ हि भूतानां। श्रुतौ विस्तरशो मया। श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष। त्वत्तः कमलपत्राक्ष। माहात्म्यमपि चाव्ययम्। माहात्म्यमपि चाव्ययम्। एवमेतद्यथार्थत्वम्। एवमेतद्यथार्थत्वम्। आत्मानं परमेश्वर। आत्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपम्। द्रष्टुमिच्छामि ते रूपम्। ऐश्वरं पुरुषोत्तम। ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यम्। मन्यसे यदि तच्छक्यम्। मया द्रष्टुमिति प्रभो। मया द्रष्टुमिति प्रभो। योगेश्वर ततो मे त्वम्। योगेश्वर ततो मे त्वम्। दर्शयात्मानमव्ययम्। दर्शयात्मानमव्ययम्। श्रीभगवानुवाच। श्रीभगवानुवाच। पश्य मे पार्थरूपाणि। पश्य मे पार्थरूपाणि। शतशोऽथ सहस्रशः। शतशोऽथ सहस्रशः। नानाविधानि दिव्यानि। नानाविधानि दिव्यानि। नानावर्णाकृतीनि च। नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान्। पश्यादित्यान् वसून् रुद्रान्। अश्विनौ मरुतस्तथा। अश्विनौ मरुतस्तथा। बहून्यदृष्टपूर्वाणि। बहून्यदृष्टपूर्वाणि। पश्याश्चर्याणि भारत। पश्याश्चर्याणि भारत। इहैकस्थं जगत्कृत्स्नम्। इहैकस्थं जगत्कृत्स्नम्। पश्याद्य सचराचरम्। पश्याद्य सचराचरम्। मम देहे गुडाकेश। मम देहे गुडाकेश। यच्चान्यद्द्रष्टुमिच्छसि। यच्चान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम्। न तु मां शक्यसे द्रष्टुम्। अनेनैव स्वचक्षुषा। अनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः। दिव्यं ददामि ते चक्षुः। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वा ततो राजन्। एवमुक्त्वा ततो राजन्। राजन्। महायोगेश्वरो हरिः। महायोगेश्वरो हरिः। दर्शयामास पार्थाय। दर्शयामास पार्थाय। परमं रूपमैश्वरम्। परमं रूपमैश्वरम्। अनेकवक्त्रनयनम्। अनेकवक्त्रनयनम्। अनेकाद्भुतदर्शनम्। अनेकाद्भुतदर्शनम्। अनेकदिव्याभरणम्। अनेकदिव्याभरणम्। दिव्यानेकोद्यतायुधम्। दिव्यानेकोद्यतायुधम्। दिव्यमाल्याम्बरधरम्। दिव्यमाल्याम्बरधरम्। दिव्यगन्धानुलेपनम्। दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवम्। सर्वाश्चर्यमयं देवम्। अनन्तं विश्वतोमुखम्। अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य। दिवि सूर्यसहस्रस्य। भवेद्युगपदुत्थिता। भवेद्युगपदुत्थिता। यदि भासदृशी सा स्यात्। यदि भासदृशी सा स्यात्। भासस्तस्य महात्मनः। भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृत्स्नम्। तत्रैकस्थं जगत्कृत्स्नम्। प्रविभक्तमनेकधा। प्रविभक्तमनेकधा। अपश्यद्देवदेवस्य। अपश्यद्देवदेवस्य। शरीरे पाण्डवस्तदा। शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टो। ततः स विस्मयाविष्टो। हृष्टरोमा धनञ्जयः। हृष्टरोमा धनञ्जयः। प्रणम्य शिरसा देवम्। प्रणम्य शिरसा देवम्। कृताञ्जलिरभाषत। कृताञ्जलिरभाषत। अर्जुन उवाच। अर्जुन उवाच। पश्यामि देवांस्तव देवदेहे। पश्यामि देवांस्तव देवदेहे। सर्वांस्तथा भूतविशेषसङ्घान्। सर्वांस्तथा भूतविशेषसङ्घान्। ब्रह्माणमीशं कमलासनस्थम्। ब्रह्माणमीशं कमलासनस्थम्। ऋषींश्च सर्वानुरगांश्च दिव्यान्। ऋषींश्च सर्वानुरगांश्च दिव्यान्। अनेकबाहूदरवक्त्रनेत्रम्। अनेकबाहूदरवक्त्रनेत्रम्। पश्यामि त्वां सर्वतोऽनन्तरूपम्। पश्यामि त्वां सर्वतोऽनन्तरूपम्। नान्तं न मध्यं न पुनस्तवादिम्। नान्तं न मध्यं न पुनस्तवादिम्। पश्यामि विश्वेश्वर विश्वरूप। पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिणं च। किरीटिनं गदिनं चक्रिणं च। तेजोराशिं सर्वतो दीप्तिमन्तम्। तेजोराशिं सर्वतो दीप्तिमन्तम्। पश्यामि त्वां दुर्निरीक्ष्यं समन्तात्। पश्यामि त्वां दुर्निरीक्ष्यं समन्तात्। दीप्तानलार्कद्युतिमप्रमेयम्। दीप्तानलार्कद्युतिमप्रमेयम्। त्वमक्षरं परमं वेदितव्यम्। त्वमक्षरं परमं वेदितव्यम्। त्वमस्य विश्वस्य परं निधानम्। त्वमस्य विश्वस्य परं निधानम्। त्वमव्ययः शाश्वतधर्मगोप्ता। त्वमव्ययः शाश्वतधर्मगोप्ता। सनातनस्त्वं पुरुषो मतो मे। सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यम्। अनादिमध्यान्तमनन्तवीर्यम्। अनन्तबाहुं शशिसूर्यनेत्रम्। अनन्तबाहुं शशिसूर्यनेत्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। स्वतेजसा विश्वमिदं तपन्तम्। स्वतेजसा विश्वमिदं तपन्तम्। द्यावा पृथिव्योरिदमन्तरं हि। द्यावा पृथिव्योरिदमन्तरं हि। व्याप्तं त्वयैकेन दिशश्च सर्वाः। व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रं तवेदम्। दृष्ट्वाद्भुतं रूपमुग्रं तवेदम्। लोकत्रयं प्रव्यथितं महात्मन्। लोकत्रयं प्रव्यथितं महात्मन्।